Okay. Sarvam jagatam tvam tishtati,
प्रत्येति तं भूमिरापोनलोमिलोमः तं चत्वारिवा आत्मदानि तं गणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारे स्थितोऽसि नित्यं तं शक्तित्रयात्मकः वां योगिनाध्यायन्ते नित्यं तं ब्रह्मात्मं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरं गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं कारेण रुद्धं एतत्तवमनुस्वरूपं ककारः पूर्वरूपम् अकारो मुख्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धिः सैषा गणेशी विद्या कनकऋषिः विश्रुद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती यः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशं कृशधारिणं तथञ्जवतं हस्ते बिभ्राणं मोषयध्वय रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासितं रक्तचिन्तनयुक्ताङ्गं रक्तपुष्परिष्टिपूर्णं भक्तानगं वृन्देहं जगत्कारणमक्षरम् भद्रं कर्णेभिश्वनियामदेवा भद्रं पश्येमाक्षभिर्यजत्राः त्रैरङ्गैस्तु श्रवांसस्तनाभिर्विषेण दे पहि गङ्गिदायुः स्वस्ति न इन्द्र वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्वाक्ष्योरिष्णेन स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः इमं मे वरंश देहमज्ञाचुमृडया त्वामवस्विराजये तत्त्वायां ब्रह्मणानन्दमानस्तदाशास्तेजमानोहर्भिः अहेरमानोपदेहमोऽस्मिञ्जरानी गङ्गाध्रुवसरितानावाहयामि सप्तसागरानावाहयामि घोरघोरतरेभ्यः सर्वेभ्यश्च पशुर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः ये भूताः प्रचलन्ति दिवानक्रम्बरे गच्छन्तो त्वरितस्य प्रेष्याः तेभ्यो बलिं पुष्टिकामोहरान्मये पुष्टिं पुष्टिपचर्दधातु जय गणेश महाराज की जय बोलो गणेश महाराज की जय बोलो गणेश महाराज की जय बोलो गणेश महाराज की गणपति बप्पा जय बोलो गणेश महाराज की जय बोलो गणेश महाराज की जय बोलो गणेश महाराज की Yeah.